ॐ नित्यागतायै नमः। ॐ अनन्तनित्यायै नमः। ॐ नन्दिन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्यायै नमः। ॐ सरस्वत्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ ईशावास्यायै नमः। ॐ महामायायै नमः। ॐ महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ हल्लेखायै नमः। ॐ परमायै नमः। ॐ शक्त्यै नमः। ॐ मातृकाबीजरूपिण्यै नमः। ॐ नित्यागतायै नमः। ॐ नित्यबोधायै नमः। ॐ नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ स्वप्रकाशात्मरूपिण्यै नमः। ॐ त्रिपुरायै नमः। ॐ भैरव्यै नमः। ॐ विद्यायै नमः। ॐ हंसायै नमः। ॐ वागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ वाग्देव्यै नमः। ॐ महारात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ त्रिलोचनायै नमः। ॐ भद्रकाल्यै नमः। ॐ कराल्यै नमः। ॐ महाकाल्यै नमः। ॐ तिलोत्तमायै नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायै नमः। ॐ शुभायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रिलोकजनन्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ क्रियालक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ चान्द्र्यै नमः। ॐ दाक्षायण्यै नमः। ॐ शिवायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ वेलायै नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ परायै नमः। ॐ कालिम्नये नमः। ॐ पाञ्चिकायै नमः। ॐ वाग्मे नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानाय नमः। ॐ वेदगर्भायै नमः। ॐ अम्बिकायै नमः। ॐ धृतायै नमः। ॐ सङ्ख्यायै नमः। ॐ जातायै नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ नित्यागतायै नमः। ॐ अनन्तनित्यायै नमः। ॐ नन्दिन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्यायै नमः। ॐ सरस्वत्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ ईशावास्यायै नमः। ॐ महामायायै नमः। ॐ महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ हल्लेखायै नमः। ॐ परमायै नमः। ॐ शक्त्यै नमः। ॐ मातृकाबीजरूपिण्यै नमः। ॐ नित्यागतायै नमः। ॐ नित्यबोधायै नमः। ॐ नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ स्वप्रकाशात्मरूपिण्यै नमः। ॐ त्रिपुरायै नमः। ॐ भैरव्यै नमः। ॐ विद्यायै नमः। ॐ हंसायै नमः। ॐ वागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ वाग्देव्यै नमः। ॐ महारात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ त्रिलोचनायै नमः। ॐ भद्रकाल्यै नमः। ॐ कराल्यै नमः। ॐ महाकाल्यै नमः। ॐ तिलोत्तमायै नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायै नमः। ॐ शुभायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रिलोकजनन्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ क्रियालक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ चान्द्र्यै नमः। ॐ दाक्षायण्यै नमः। ॐ शिवायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ वेलायै नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ परायै नमः। ॐ कालिम्नये नमः। ॐ पाञ्चिकायै नमः। ॐ वाग्मे नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानाय नमः। ॐ वेदगर्भाय नमः। ॐ अम्बिकायै नमः। ॐ धृतायै नमः। ॐ सङ्ख्यायै नमः। ॐ जातायै नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ दिव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ नित्यागतायै नमः। ॐ अनन्तनित्यायै नमः। ॐ नन्दिन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्यायै नमः। ॐ सरस्वत्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ ईशावास्यायै नमः। ॐ महामायायै नमः। ॐ महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ हल्लेखायै नमः। ॐ परमायै नमः। ॐ शक्त्यै नमः। ॐ मातृकाबीजरूपिण्यै नमः। ॐ नित्यागतायै नमः। ॐ नित्यबोधायै नमः। ॐ नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ स्वप्रकाशात्मरूपिण्यै नमः। ॐ त्रिपुरायै नमः। ॐ भैरव्यै नमः। ॐ विद्यायै नमः। ॐ हंसायै नमः। ॐ वागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ वाग्देव्यै नमः। ॐ महारात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ त्रिलोचनायै नमः। ॐ भद्रकाल्यै नमः। ॐ कराल्यै नमः। ॐ महाकाल्यै नमः। ॐ तिलोत्तमायै नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायै नमः। ॐ शुभायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रिलोकजनन्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ क्रियालक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ चान्द्र्यै नमः। ॐ दाक्षायण्यै नमः। ॐ शिवायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ वीलायै नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ परायै नमः। ॐ कालिम्नये नमः। ॐ पाञ्चिकायै नमः। ॐ वाग्मे नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानाय नमः। ॐ वेदगर्भायै नमः। ॐ अम्बिकायै नमः। ॐ धृतायै नमः। ॐ सङ्ख्यायै नमः। ॐ जातायै नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ नित्यागतायै नमः। ॐ अनन्तनित्यायै नमः। ॐ नन्दिन्यै नमः। ॐ जनरञ्जन्यै नमः। ॐ नित्यप्रकाशिन्यै नमः। ॐ स्वप्रकाशस्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्यायै नमः। ॐ सरस्वत्यै नमः। ॐ भोगवैभवसन्धात्र्यै नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ॐ ईशावास्यायै नमः। ॐ महामायायै नमः। ॐ महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ हल्लेखायै नमः। ॐ परमायै नमः। ॐ शक्त्यै नमः। ॐ मातृकाबीजरूपिण्यै नमः। ॐ नित्यागतायै नमः। ॐ नित्यबोधायै नमः। ॐ नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। ॐ स्वप्रकाशात्मरूपिण्यै नमः। ॐ त्रिपुरायै नमः। ॐ भैरव्यै नमः। ॐ विद्यायै नमः। ॐ हंसायै नमः। ॐ वागीश्वर्यै नमः। ॐ शिवायै नमः। ॐ वाग्देव्यै नमः। ॐ महारात्र्यै नमः। ॐ कालरात्र्यै नमः। ॐ त्रिलोचनायै नमः। ॐ भद्रकाल्यै नमः। ॐ कराल्यै नमः। ॐ महाकाल्यै नमः। ॐ तिलोत्तमायै नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायै नमः। ॐ शुभायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशायै नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रिलोकजनन्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोक्यविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ क्रियालक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ प्रसादिन्यै नमः। ॐ उमायै नमः। ॐ भगवत्यै नमः। ॐ दुर्गायै नमः। ॐ चान्द्र्यै नमः। ॐ दाक्षायण्यै नमः। ॐ शिवायै नमः। ॐ प्रत्यङ्गिरायै नमः। ॐ धरायै नमः। ॐ वेलायै नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियायै नमः। ॐ पार्वत्यै नमः। ॐ परमायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मविद्याप्रदायिन्यै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ वाण्यै नमः। ॐ पञ्चभूतात्मिकायै नमः। ॐ परायै नमः। ॐ कालिम्नये नमः। ॐ पाञ्चिकायै नमः। ॐ वाग्मे नमः। ॐ हविषे नमः। ॐ प्रत्यधिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानाय नमः। ॐ वेदगर्भाय नमः। ॐ अम्बिकायै नमः। ॐ धृतायै नमः। ॐ सङ्ख्यायै नमः। ॐ जातायै नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ विभावर्यै नमः। ॐ ज्योतिष्मत्यै नमः। ॐ महामात्रे नमः। ॐ सर्वमन्त्रफलप्रदायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। ॐ सहस्रादित्यसङ्काशायै नमः। ॐ चन्द्रिकायै नमः। ॐ लक्ष्मीनारायणाय नमः।